श्रीगणेशाय नमः। ॐ चञ्चन्मौक्तिकहेममण्डनयुता मातातिरक्ताम्बरा तन्वङ्गी नयनत्रयातिरुचिरा वालार्कवद्भासुरा या दिव्याङ्कुशपाशभूषितकरा देवी सदा भीतिहा चित्तस्था भुवनेश्वरी भवतु नः सेयं मुदे सर्वदा। कर्णस्वर्णविलोलकुण्डलधरा मापीनवक्षोरुहाम् मुक्ताहारविभूषणां परिलसद्धम्मिल्लसन्मल्लिकाम् लीलालोलितलोचनां शशिमुखी माबद्धकाञ्चीस्रजम् दीप्यन्तीं भुवनेश्वरीमनुदिनं वन्दामहे मातरम्। ऐन्दव्याकलयावतंसितशिरो विस्तारिनादात्मकं तद्रूपं जननि स्मरामि परमं सन्मात्रमेकं तव। यत्रोदेति पराभिदा भगवती भासां हि तासां पदम् पश्यन्ति मनुमध्यमा विहरति स्वैरं च सा वैखरी। आदिक्षान्तविलासलालसतया तासां तुरीया तुया क्रोडीकृत्य जगत्त्रयं विजयते वेदादिविद्यामयी। तां वाचं मयि सम्प्रसादय सुधा कल्लोलकोलाहल क्रीडाकर्णनवर्णनीय कविता साम्राज्यसिद्धिप्रदा। कल्पादौ कमलासनोऽपि कलया विद्धा कयाचित् किल त्वां ध्यात्वाङ्कुरयाञ्चकार चतुरो वेदाश्च विद्याश्च ताः। तन्मातर्ललिते प्रसीद सरलं सारस्वतं देहि मे यस्यामोदमुदीरयन्ति पुलकैरन्तर्गता देवताः। मातर्देहभृता महोधृतिमयी नादैकरेखामयी सा त्वं प्राणमयी हुताशनमयी बिन्दुप्रतिष्ठामयी। तेन त्वां भुवनेश्वरीं विजयिनीं ध्यायामि जायां विभो स्त्वत्कारुण्यविकासि पुण्यमतयः खेलन्तु मे सूक्तयः। त्वामश्वत्थदलानुकारमधुरा माधारबद्धोदरां संसेवे भुवनेश्वरीमनुदिनं वाग्देवतामेव ताम्। तन्मे शारदकौमुदी परिचयामोदं सुधासागर स्वैरोज्जागरबीजिबिभ्रमजितो दीप्यन्तु दिव्या गिरः। लेखप्रस्तुतवेद्यवस्तुसुरभिश्रीपुस्तकोत्तंसितो मातः स्वस्तिकृदस्तु मे तव करो वामोभिरामः श्रिया। सद्यो विद्रुमकन्दली सरलता सन्दोहसान्द्राङ्गुलिर्मुद्रा बोधमयीं दधत्तदपरोऽप्यास्ता
कामपास्तभ्रमः मातः पादगजालमूलदलनक्रीडा कठोरादृशः कारुण्यामृतकोमलास्तव मयि स्फूर्जन्तु सिद्ध्यूर्जिताः आभिः स्वाभिमतप्रबन्धलहरी साकूतकौतूहलाभ्रान्तस्वान्तचतुर्मुखोचितगुणोद्गारां करिष्ये गिरम् त्वामाधारचतुर्दलाम्बुजगतां वाग्बीजगर्भे यजे प्रत्यावृत्तिभिरादिभिः कुसुमितां मायालतामुन्नताम् चूडामूलपवित्रपत्रकमलप्रेङ्घोल खेलत्सुधा कल्लोलाकुलचक्रमचमत्कारैकलोकोत्तराम् सोऽहं त्वत्करुणाकटाक्षशरणः पञ्चाध्वसञ्चारतः प्रत्याहृत्य मनोवसामि रसना रङ्गं ममालिङ्गतु श्रीसर्वज्ञविभूषणीकृतकला निष्यन्दमानामृत स्वच्छन्दस्फटिकाद्रिसान्द्रितपयः शोभावती भारती मातर्मातृकया विदर्भितमिदं गर्भीकृतानाहत स्वच्छन्दध्वनिपेयमध्वनिरतं चन्द्रार्कनिद्रागिरौ संसेवे विपरीतरीतिरचनोच्चारादकारावधि स्वाधीनामृतसिन्धुबन्धुरमहो मायामयं ते महः तस्मान्नन्दनचारुचन्दनतरुच्छायासु पुष्पासव स्वैरास्वादनमोदमानमनसा मुद्दामवामभ्रुवाम् वीणाभङ्गितरङ्गितस्वरचमत्कारोऽपि सारोज्झितो येन स्यादिह देहि मे तदभितः सञ्चारि सारस्वतम् आधारे हृदये शिखापरिसरे सन्धाय मेधामयीं त्रेधा बीजतनुमनून करुणा पीयूषकल्लोलिनीम् त्वां मातर्जपदो निरङ्कुशनिजाद्वैतामृता स्वादना प्रज्ञाम्भश्चुलुकैः स्फुरन्तु पुलकैरङ्गानि तुङ्गानि मे वाणी बीजमिदं जपामि परमं तत्कामराजाभिदं मातः सान्तपरं विसर्गसहितौ कारोत्तरं तेन मे दीर्घान्दोलितमौलिकीलितमणिप्रारब्धनीराजनैर्धीरैः पीतरसा निरन्तरमसौ वाग्जृम्भतामद्भुता चूडाचन्द्रकला निरन्तरगलत्पीयूषबिन्दुश्रिया सन्देहोचितमक्षसूत्रवलयं या बिभ्रति निर्भरम् अन्तर्मन्त्रमयं स्वमेव जपति प्रत्यक्षवृत्त्यक्षरम् सा त्वं दक्षिणपाणिनां भवितर श्रेयांसि भूयांसि मे बद्ध्वा स्वस्तिकमासनं सितरुचिच्छेदा बदातच्छवी श्रेणी श्रीसुभगं भविष्णु सततं व्याजृम्भमाणेऽम्बुजे
दिव्यन्तीमधिवामजानुरुचिरं न्यस्तेन हस्तेन तां नित्यं पुस्तकधारणप्रणयिनीं सेवे गिरामीश्वरीम्। तन्मे विश्वपथीन विलसन्निस्सीमसारस्वत श्रोतो बीजिविचित्रभङ्गि सुभगा बिभ्राजतां भारती। यामाकर्ण्यविघूर्णमानमनसः प्रेङ्घोलितैर्मौलिभिर्मीलद्भिर्नयनाञ्जलैः सुमनसो निन्देयुरिन्दोः कलाम्। आदौ वाग्भवमिन्दुबिन्दुमधुरं झान्ते च कामात्मकं योगान्ते कषयोस्तृतीयमिति ते बीजत्रयं ध्यायता। सार्धं मातृगया विलोमविषमं सन्धाय बन्धच्छिदा वाचान्तर्गतया महेश्वरि मया मात्राशतं जप्यते। तत्सारस्वतसार्वभौमपदवी सद्यो ममद्योतताम् यत्राज्ञाविहितैर्महाकविशतैः स्फीतां गिरं चुम्बताम्। चैत्रोन्मीलितकेलिकोकिलकुहूकारावताराञ्चित श्लाघासिञ्चित पञ्चमश्रुतिसमाहारोऽपि भारोपमः। वाग्बीजं भुवनेश्वरीं वदवदेत्युच्चार्य वाग्बादिनीं स्वाहावर्णविशीर्णपातकभरां ध्यायामि नित्यां गिरम्। वीणापुस्तकमक्षसूत्रवलयं व्याजृम्भमम्भोरुहम् बिभ्राणामरुणांशुभिः करतलैराविर्भवद्बिभ्रमाम्। तन्मातः कृपया तरङ्गयतरां विद्याधिपत्यं मयि ज्योत्स्नासौरभचौरकीर्तिकवितासेव्यैकसिंहासनम्। कालाज्ञादिशिवावसानभवनप्राग्भारकुक्षिम्भरि प्रज्ञाम्भः परिपाकपीवरपरानन्दप्रतिष्ठास्पदम्। लेखाभिस्तुहिनद्युतैरिव कृतं वाग्बीजमुच्चैः स्फुरत् ताराकारकरालबिन्दुपरितो माया त्रिधा वेष्टितम्। पूर्णेन्दोरुदरे तदेतदखिलं पीयूषगौराक्षरम् श्रोतः सम्भ्रमसम्भृतं स्मरति यो जिह्वाञ्चले निश्चलः। तस्य त्वत्करुणाकटाक्षकणिका सङ्क्रान्तिमात्रादपि स्वान्ते शान्तिमुपैति दीर्घजडता जाग्रद्विकाराग्रणीः। तस्मादाशु जगत्त्रयाद्भुतरसाद्वैतप्रतीतिप्रदं सौरभ्यं परमभ्युदेति वदनाम्भोजे गिरां बिभ्रमैः। आद्यो मौलिरथापरो मुखमीनेत्रे च कर्णाभुः नासावंशपुटेरिरि तदनुजौ वर्णौ कपोलद्वयम्। दन्ताश्चोर्ध्वमधस्तथौष्ठयुगलं सन्ध्यक्षराणि क्रमात् जिह्वामूलमुदग्रबिन्दुरपि च ग्रीवा
विसर्गीश्वरः कादिर्दक्षिणतो भुजस्तदितरो वर्गश्च वामो भुज ष्टादिस्तादिरनुक्रमेण चरणौ कुक्षिद्वयं ते पफौ वंशः पृष्ठभवोऽथ नाभिहृदये वादित्रयं धातवो याद्याः सप्त समीरणश्च सपरः क्षः क्रोध इत्यम्बिके एवं वर्णमयं वपुस्तव शिवे लोकत्रयव्यापकम् योऽहं भावनया भजत्यवयवे स्वारोपितैरक्षरैः मूर्तिभूय दिवावसानकमलाकारैः शिरश्शायिभिः स्तं विद्याः समुपासते करतलैर्दृष्टिप्रसादोत्सुकाः ये जानन्ति जपन्ति सन्ततमभिध्यायन्ति गायन्ति वा तेषामास्यमुपास्यते मृदुपदन्यासैर्विलासैर्गिराम् किं च क्रीडति भूर्भुवः स्वरभितः श्रीचन्दनस्यन्दिनी कीर्तिः कार्तिकरात्रिकैरवसभा सौभाग्यशोभाकरी मायाबीजविदर्भितं पुनरिदं श्रीकूर्मचक्रोदितं दीपाम्नाय विदो जपन्ति खलु ये तेषां नरेन्द्राः सदा सेवन्ते चरणौ किरीटबलभी विश्रान्तरत्नाङ्कुरज्योत्स्ना मेदुरमेदिनी तलरजो मिश्राङ्गरागश्रियः श्रीबीजं सकलाक्षरादिषु पुनः क्रोधाक्षरान्ते भवेदेवं यो भजते च ते तनुमिमां तस्याग्रतो जाग्रति लक्ष्मीः सिन्धुरदानगन्धलहरी लोभान्धपुष्पन्धया श्रेणीबन्धुरशृङ्खला नियमिते बापैति नैव क्वचित् यस्त्वां विद्रुमपल्लवद्रवमयीं लेखामिवालोहिता मात्मानं परितः स्फुरत्रिवलयां मायामभिध्यायति तस्मै निन्दितचन्दनेन्दुकदली कान्तारहारस्रजो निःश्वासभ्रमबाष्पदाह गहना मूर्च्छन्ति तास्त्रियः मातः श्रीभगमालिनीत्यभिधया दिव्यागमोत्तंसिताम् त्वामानन्दमयीमनुस्मरति यस्तं नाम वामभ्रुवः बाहुस्वस्तिकपीडितैः स्तनतटैर्दैन्याञ्चितैश्चाटुभिर्निरन्ध्रैः पुलकाङ्कुलैर्मुकुलितैर्ध्यायन्ति नेत्राञ्चलैः यस्त्वां ध्यायति रागसागरतरत्सिन्दूरनौकान्तरा स्वैरोज्जागरपद्मरागनलिनी पुष्पासनाध्यासिनी वालादित्यसपत्नरत्नरुचिरप्रत्यङ्गभूषारुचिः श्रेणीसम्मिलिताङ्गरागवसनास्तस्य स्मरन्त्यङ्गनाः कर्पूरं कुमुदाकरं कमलिनीपत्रं कलाकौशलम्
कूजत्कोकिलगामिनी कुलकुहकल्लोलकोलाहलम् शङ्कन्ते प्रलयानलस्मरमः पस्मारवेगातुराः कम्पन्ते निपतन्ति हन्तनगिरं मुञ्चन्ति शोचन्ति च। श्रीमृत्युञ्जय नामधेय भगवच्चैतन्यचन्द्रात्मिके ह्रीङ्गारि प्रथमातमांसि दलयत्वं हंस सञ्जीविनी जीवं प्राणविजृम्भमाण हृदयग्रन्थिस्थितं मे गुरु त्वां सेवे निजबोधलावरवसा स्वाहा भुजामीश्वरी। एवं त्वाममृतेश्वरीमनुदिनं रागानिशाकामुक स्वान्ते सन्ततभासमानबपुषं साक्षाद्यजन्ते तु ये ते मृत्योः कवलीकृतत्रिभुवना भोगस्य मौलौ पदम् दत्त्वा भोगमहो ददौ निरवधि क्रीडन्ति तैस्तैः सुखैः। जागृद्बोधसुधामयूखनिजयैराप्लाव्य सर्वादिशो यस्याः कापि कलाकलङ्करहिता षट्चक्रमाक्रामति दैन्यध्वान्तविदारणैकचतुरा वाचं परां तन्वती सा नित्या भुवनेश्वरी विहरतां हंसीव मन्मानसे। त्वं माता पितरौ त्वमेव सुहृदस्त्वं भ्रातरस्त्वं सखा त्वं विद्या त्वमुदारकीर्तिचरितं त्वं भाग्यमत्यद्भुतम् किं भूयः सकलं त्वमीहितमिति ज्ञात्वा कृपाकोमले श्रीविश्वेश्वरि सम्प्रसीद शरणं मातः परं नास्ति मे। श्रीसिद्धिनाथ इति गोपि युगे चतुर्थे प्राविर्बभूव करुणा वरुणालयेऽस्मिन् श्रीशम्भुरित्यभिधया समयि प्रसन्नं चेतश्चकार सकलागमचक्रवर्ती तस्याज्ञया परिणतान्वयसिद्धविद्या वेदास्पदैः स्तुतिपदैर्वचसां विलासैः तस्मादनेन भुवनेश्वरि वेदगर्भे सद्यः प्रसीद वदने मम सन्निधेः। येषां परं न कुलदैवतमम्बिके त्वं तेषां गिरा मम गिरो न भवन्तु मिश्राः तैस्तु क्षणं परिचिते विषयेऽपि वासो मा भूत् कदाचिदपि सन्ततमर्थये त्वाम्। श्रीशम्भुनाथ करुणाकर सिद्धिनाथ श्रीसिद्धिनाथ करुणाकर शम्भुनाथ सर्वापराधमलिनेऽपि मयि प्रसन्नं चेता कुरुष्व शरणं मम नान्यदस्ति। इत्थं प्रतिक्षणमुदश्रु विलोचनस्य पृथ्वीधरस्य पुरतः स्फुटमाविरासीत् दत्त्वा वरं भगवती हृदयं प्रविष्टा शास्त्रैः स्वयं नवनवैश्च मुखे वतीर्णा
वाक्सिद्धिमेव मधुलामवलोक्य नाथः श्रीशम्भुरस्य महतीमपितां प्रतिष्ठाम् स्वस्मिन् पदे त्रिभुवनागमवन्द्यविद्या सिंहासनैकरुचिरे सुचिरं चकार भूमौ शय्यावचसि नियमः कामिनीभ्यो निवृत्तिः प्रातर्जातिबिटपसमिधा दन्तजिह्वा विशुद्धिः पत्रावल्यां मधुरमशनं ब्रह्मवृक्षस्य पुष्पैः पूजा होमौ कुसुमवसनालेपनान्युज्ज्वलानि इत्थं मासत्रयमविकलं यो व्रतस्थः प्रभाते मध्याह्ने वास्तमनसमये कीर्तयेदेकचित्तः तस्योल्लासैः सकलभुवनाश्चर्यभूतैः प्रभूतैः विद्याः सर्वाः सपदि वदने शम्भुनाथ प्रसादाद् व्रतेन हीनोऽप्यनवाप्तमन्त्रः श्रद्धाभिशुद्धोऽनुदिनं पठेद्यः तस्यापि वर्षादनवद्य सद्यः कवित्वहृद्याः प्रभवन्ति विद्याः कोऽप्यचिन्त्यः प्रभावोऽस्य स्तोत्रस्य प्रत्ययावहः श्रीशम्भोराज्ञया सर्वाः सिद्धयोऽस्मिन् प्रतिष्ठिताः यन्मात्रा बिन्दुबिन्दुद्वितयपदपदद्वन्द्ववर्णाधीनं भक्त्या भक्त्यानुपूर्व्य प्रभवकृतवशा व्यक्तमव्यक्तमम्ब मोहादज्ञानदो वा पठितमपठितं साम्प्रतं स्तोत्रमेतत् तत्सर्वं साङ्गमास्तां त्रिभुवनवरदे देवी विद्ये प्रसीद इति श्रीपृथ्वीधराचार्य विरचितं श्रीभुवनेश्वरी स्तोत्रं श्रीसिद्धसारस्वतापरपर्यायं जय जय हरिकविमल्लभट्ट लिखितं समाप्तं शुभं भवतु तमाम्।